ओम। ईशान तत्पुरुष घोराक्षो वामदेव संज्ञश्च सद्यो जाता भयेति मंत्राणाम देवता क्रमात् पंच। तो मूर्धनि ईशानः, आनने तत्पुरुषः, हृदये सद्यो जातः घोरः, पादयो गुह्ये वामदेवः, सद्यो जातः पादे एवं भवति पूर्वात्। तो क्वचित् खोडान्यास विधाने तो हसां सीं सूं हसैं सौं सः एभ्य एव न्यासः क्रियते। अत्र सकारः नास्ति, प्रपञ्चसारे सकारः नास्ति। आं हीं हों ऐं होमः इत्येव हकार गगनमन्त्र गगनबीजाक्षरेण ह्रस्व तत्र किं भवति, स्वरे स्वरे हि मिश्रितः मिश्रितेभ्यः भवति। इदानीं मूर्धानन हृद्गुह्यपादेषु जातम् ऊर्ध्वप्रागोदकपश्चिम आननेषु विन्यसेत। तदनन्तरं भवति मुखे न्यासः। ईशान तत्पुरुष वामदेव संज्ञः सद्यो जातादयः, ये केवलं विवरणकारेण एवं लिखितं, मूले तु तन्नास्ति। मूर्धानन गुह्यकपादेषु नामभिस्वबीजात्यैः ऊर्ध्वप्राग्दक्षोदक पश्चिमगेषु आननेषु विन्यसेत। तो तत् ऊर्ध्वं प्राक् दक्षिण ऊर्ध्वम अंगुष्ठेन ईशान, और तर्जन्या तत्पुरुषः, तर्जन्या मध्यमया दक्षकर्णमूले ईशानः, वामदेवः, वामे ईशान अघोरः, और अनामिकया दक्षकर्णे अघोरः, वामदेवः अनामिकया वामकर्णे, और कनिष्ठिकया कंठ चोरकूपे अर्थात कंठकूपे। तो एवं भवति आननन्यासः। प्रतिपाद्य निजं शरीरमेवं प्रजपेदिन्द्रियलक्षकं शिवात्मा जुहुयाद दशांशतस्तदन्ते मधुराग्तै करवीरज प्रसूनैः स्वशरीरम एवं प्रतिपाद्य। अर्थात शरीरम तत्र प्रतिविज्ञाहृदये वर्तते, शरीरादिषु चैत्यमानेषु अपि चिदात्मैक्य प्रतिपत्तिदार्ढ्यं जीवनमुक्तः जीवनमुक्तिः। स्वशरीरे पंचानन न्यासेन यद्वा तत्पुरुष इत्यादीनां न्यासेन शरीरे दिव्यत्वम् आतीयते, चैतन्यम् आतीयते। एवं स्वशरीरम् एव निजं स्वशरीरम् एवं प्रतिपाद्य प्रजभेद इंद्रिय लक्षकम शिवात्मा, अर्थात द्वादश लक्षम शिवात्मा शिवस्य शिवतुल्यः शिवसदृशः भूत्वा द्वादश लक्ष प्रसाद मंत्रस्य प्रासाद मंत्रस्य जपं कुर्यात्। जुहुयाच्च तददशांश तदस्तं तदन्ते मधुरान्ते करवीरज प्रसूनैः। तदनन्तरं तस्य दशांशं द्वादशलक्षम् अर्थात 1,000 द्वादशसहस्रं तस्य जपं कुर्यात्। मधुर त्रिमधुर संपृक्तैः करवीर पुष्पेभ्यः होमं कुर्यात्। यद्वा वैकल्पिकेन कुसुमैर्जवा जपा कुसुमेन गुडहल इति पदवाच्येन समुत्थितै कमलैर्वा यद्वा कमलेभ्यः कमलपुष्पेभ्यः विमलेन पायसेन वा कमलैर्वा विमलेन पायसेन पायसेन पायसान्नेन तस्य दशांशं होमं कुर्यात्। अस्य यन्त्रं किम्? अष्टपत्र गुणवृत्तराशिभिर्वीथि कल्पतरुभिः समावृतम्। अष्टपत्र गुणवृत्त गुण त्रिवृत्तम् और राशिभिः वीथि कल्पतरुभिः समाहितं। तत्र वीथिः निर्मीयते, तत्र कल्पतरूणां भावना क्रियते। एवं मण्डलं प्रविधाय प्रतिविधाय शूलिनः पीठमत्र नवशक्तिभिर्यजेत। तो शूलिनः परमेश्वरस्य ईदृशं पीठं निर्माय नवशक्तिभिर्यजेत। नवशक्तयः सन्ति, यथा ये अत्र येन वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः इति मन्त्रः स्मर्यते, तस्य एव वामा ज्येष्ठा रौद्री काली काली करबलादि अविकरण्यो, कलविकरणी बलविकरणी और बलप्रमदनी सर्वभूतदमनी मनोन्मनी
आदौ वामा ज्येष्ठा रौद्री और काली इति उच्चार्य कलविकर्णी बलविकर्णी बलप्रवदनी सर्वभूतदमनी मनोन्मनि एवम् आहत्य नवशक्तयः भवन्ति पीठस्य तादृशं पीठं तान् पीठे प्रोक्त निर्मिते प्रोक्तरूपेण पीठं निर्माय आसां यजनं कुर्यात्। तदनन्तरं सकलगुणात्मपदान्ते शक्तियुक्ताय चेति सम्भाष्य भूयोऽनन्ताय इति योगान्ते पीठात्मने चेति सकलगुणात्मपदान्ते सकलगुण शक्तियुक्ताय अनन्ताय योगपीठात्मने नमः। एवम् अनेन मन्त्रेण योगपीठस्य अर्चनां विधाय नमसा युक्तं स्यात् भ्रूपीठाख्यायं मनुस्समुदिष्टः। तो नमसा पीठात्मने नमः इति अस्य पीठ महायोगपीठ इति नामधेयः भवति। नवशक्तिभिः नवशक्तीन् समर्च्य तदनन्तरं पीठस्य अनन्तयोगपीठात्मने नमः इति उक्त्वा पीठस्य समर्चनं कुर्यात्। सद्यो वेद पूर्वोक्त दिक्षु मूर्तिर्विदिक्षु सन्निवृत्तिपूर्विकाश्च यजेत। तत्र ऊर्ध्वादिदिक्षु तत्पुरुष तत्र ईशान तत्पुरुष इत्यादि मूर्तीन् और विदिक्षु निवृत्त्यादि पूर्वकः। निवृत्ति प्रतिष्ठा विद्या निवृत्ति प्रतिष्ठा विद्या शांति शांत्यादि आसां कलानाम् एकैकस्य तदस्माभिः अस्य महद्विस्तरः स्वच्छन्दतन्त्रस्य अध्ययनावसरे अधिगतं, किन्तु इहापि तत्र पुनः किं भवति तस्य सिंहावलोकन्यायेन पुनः अस्य अध्ययनं करणीयम्। पीठानाम् एकैकस्य ईशान इत्यादीनां शक्तीनां कलानामपि यत्र विदिक्षु दिक्षु पञ्चवक्त्राणि विदिक्षु पञ्चवक्त्राणां पञ्चशक्तयः कलाव न्यासक्रमेण देहे मन्त्रीगन्धादिभिः समर्च्य पूर्वोक्तादिषु मूर्तिर्विदिक्षु सनिवृत्तिपूर्विकाश्च यजेत। सद्यो वेदाक्षरमाला भयवरदकरः कुन्दमन्दारु गौरौ वामः काश्मीरवर्णो भयवरदपरश्वाक्षमाला विलासी अक्षस्त्रिगवेदपाशाङ्कुशडमरु खट्वाङ्गशूलां कपालं बिभ्राणो भीमदंष्ट्रः अञ्जनरुचिरतनोः भीतिदश्चाप्यघोर अभीतिद। तत्र वामे वामभागे सद्यः अर्थात् सद्योजातः वेद अक्षर माला इत्यादि धारकः कुन्दमन्दार गौरवर्णः भवति। वामदेवः काश्मीरवर्णः भवति ये केसरसदृशः। अभयवरदपाणिः परशु वक्षमालादि धारी भवति वामदेवः। अक्षसृग्वेदपाशाङ्कुशडमरुखट् वाङ्गशूलं कपालं बिभ्राणो भीमनष्टोञ्जनरुचि अतनुः भीतिदश्चाप्यघोर। अघोरा भवति अक्षसृग् रुद्राक्षमाला वेदाः पाश अंकुश डमरु खड्वाङ्गशूल कपाल एतान् धारयति। भीमदंष्ट्रः दैव विकरालदंष्ट्रा भवति अघोरस्य। अञ्जनरुचिः कृष्ण अञ्जनसदृशः कृष्णवर्णः अघोरः भवति। विद्युतवर्णात् वेदाभयवरदकुठारान्दधः ददत्पूरुषाच्छः। विद्युतवर्णः विद्युत्सदृशः विद्युत्तडितवर्णः वेद अभय वर कुठार इत्यादीन् हस्ताभ्यां धारयन् भवति तत्पुरुषः। प्रोक्ता सर्वे त्रिनेत्रा सर्वेपि तत्पुरुषानादयः त्रिनेत्रा विधृतमुखचतुष्काश्चतुर्बाहवः सर्वेपि समानवेशभूषाधारिणः। केवलं हस्तानां बाहूनां भेदः वर्तते। बाहुषु यत्किमपि हस्तैः यत्किमपि धार्यते अस्त्रादीनि तत्र एव भेदः वर्तते। तो सर्वेपि त्रिनेत्राः विधृतमुखचतुष्काश्चतुर्बाहु चतुर्मुखाः चतुर्बाहवः भवन्ति चतुर्मुखाः। यतो हि ईशानम् ऊर्ध्वमुखः प्रायशः नैव उल्लिख्यते। तत्र
आकाशात्मकत्वात् व्योमरूपत्वात् तस्य लेखः न क्रियते। मुक्ता गौरी भयेष्टा मुक्ता गौरो भयेष्टाधिककरकमलो घोरदः पंचवक्त्र स्पीशो ध्येयो भुजनमोदुभवमुररिपुरु रुद्रेश्वरा स्युः शिवांता। बोविरे जी जी फांगटोनो। पठ्यताम्। अच्छा देखो, अनुपादाचार्याणां मते प्रासाद पद्म प्रासाद यंत्रम ईदृशं भो। आदौ त्रिवलयं त्रिवलयः तदनन्तरं चतुष्कोणं चतुष्कोणाभ्यन्तरे पुनः एक वृत्तं तस्य वृत्तस्यन्तरे अभ्यन्तरे अष्टकोणम् और सर्वान्ते हौम् इति अत्र बीजः लिख्यते। किन्तु अत्र अन्येषां मते वीथिः निर्मीयते। तत्र वीथिषु भवति ये नीप कदम्ब इत्यादि वृक्षाणां कल्पना भवति। तो तत् श्रीचक्रसदृशम् एव भवति। तारादिकं नतिमपि प्रोक्त्वा भगवत्पदं चतुर्थ्यम् इतः अग्रे पठ्यताम्। स्वदेहे पीठार्चनम न्यासक्रमेण देहे मंत्री गंधादेवी स्वदेहे पीठस्य भावना क्रियते। अत्र लिखितं क्वचित् श्रीविद्यार्णवादौ एवं स्वदेहे षट्त्रिंशत् तत्त्वात्मके स्वदेहे महायोगपीठे निजेष्ट देवतां चिन्तयेत। तदर्थत्वात् भूतानां शक्तित्वात् व्याप्तत्वात् जगति वा निवृत्ताद्यः तेजो रूपा करपदवर्णविहीना मनीषिभिः प्रोक्ता अनन्तसूक्ष्मौ च शिवोत्तमस्य तथैकपूर्वावपि मित्ररुद्रौ समूर्ति श्रीकण्ठशिखण्डिनश्च प्रागादिपत्रे विमर्शनीयाः। भूतानां भूतानां शक्तित्वात्। अच्छा, पंचमहाभूतानि शिवस्य पंचवक्त्रेषु पंचवक्त्राणि भवन्ति। तत्र ईशान तत्पुरुष इत्यादीनि पंचमहाभूतानि। कथं? ये सद्योजाता पृथिवी वामदेवः अप अस्य क्रमः विद्यते प्रतितन्त्रे। किन्तु पृथिवी अप तेज वायु आकाशानां निवृत्ति प्रतिष्ठा विद्या शांति शांत्यातीत इति कलाः सन्ति। तो एतान् व्याप्यत्वात् जगति वा निवृत्त्या शक्तित्वात् भूतानां शीथा भूतानि पंचमहाभूतानि सम्पूर्णं जगतीं व्याप्नुवन्ति। पंचमहाभूतानि जगतीं व्याप्नुवन्ति। पंचमहाभूतानां शक्तयश्च जगतीं भङ्ग्या शक्तयश्च जगतीं व्याप्नुवन्ति। यथा पंचभूतमयम् उक्तं पाङ्क्तं वा इदं सर्वं पाङ्क्तेन वा इदं सर्वं व्याप्तं। तो पांतेन अर्थात पंचभूतात्मकेन तत्तत् पंचमहाभूतावच्छिन्नेन अंतर्यामिना अंतर्यामी रूपेण प्रविष्टेन परब्रह्मणा सर्वं व्याप्तम्। एवं पृथिव्यादीनां शक्तिभिः अपि सर्वं ब्रह्माण्डजातं व्याप्तं वर्तते। तो कीदृशाः सन्ति? तेजोरूपा करपदवर्णविहीना। यत्र व्याप्तिः वर्तते तत्र निरवयवत्वम् अनिवार्यम्। कथम्? यद्यद्व्याप्तं तत्तत् व्याप्य व्याप्याकारतां प्राप्नोति। तस्य स्वतः कश्चित् आगर्भिः वा न भवति। व्याप्तिश्च शाब्दीं सृष्टिं व्याप्नुवन्ति आर्थिं च सृष्टिं व्याप्नुवन्ति। अत एव करपदवर्णहीनाः करपद इत्यादि निरवयवाः और ककारादि वर्णविहीनाः मनीषिभिः प्रोक्ता। ते शक्तयः निवृत्त्याद्या शक्तयः। अनंत सूक्ष्मौ च शिवोत्तमस्य तथैकरूपावति नेत्ररुद्रौ त्रीचशिखण्डशिखण्डिनश्च प्रागादिप्रत्येषु समर्चनीया। अष्टकोणेषु अष्टदले अनन्तः सूक्ष्मः शिवोत्तमः नेत्रः रुद्रः त्रिमूर्तिः श्रीकण्ठः शिखण्डी एतेषाम् अष्टानाम् अर्चना क्रियते। तदनन्तरम् येषाम् आयुधानां शूल अशनि वज्र
शूल अशनि शर चाप उल्लासी दुर्दंड भीषणा सर्वे। पर अच्छा, ये आयुधानां चिंतनं न क्रियते, किंतु अनंत सूक्ष्म शिवोत्तम इत्यादयः ये सन्ति शिखण्डी प्रभृतयः न अनंत सूक्ष्म इत्यादि रुद्राः, ते सर्वेषाम् एकैकस्य हस्ते शूल अशनि शर चाप इत्यादीनि गृहीतानि सन्ति। ते सर्वे दोर्दण्ड भीषणाः सन्ति। पदमासनाश्च नानाविधभूषणभूषिताः स्त्रीनेत्राश्च सर्वे पदमासने निवत्था पदमासनं निवध्य आसीनाः और नानाविधभूषणेभ्यः अलङ्कृतगात्राः सन्ति। पाटलं भवति पीतवर्णं, यद्वा पाटलं भवति पिङ्क इति देशभाषायां। पाटलपीतसितारुण शितसिक्त शितरक्तशित प्रभाश्च धूम्रान्ता कोटीरघटित विलसत् शशिकला युताश्च मूर्तयः क्रमशः। आसां तत्र एवं प्राप्यते अनन्तः पाटलवर्णाः, सूक्ष्माः पीतवर्णाः, शिवोत्तमाः सितवर्णः, श्वेतवर्णः, एकरुद्रः, एकनेत्रः भवति अरुणवर्णः, एकरुद्रः भवति श्वेतवर्णः, रक्तः भवति रक्तवर्णः भवति त्रिमूर्ति, और क्षिति प्रभः भवति श्रीकण्ठः, और शिखण्डी भवति धूम्रवर्ण। कोटिरघटितं विलसत् शशिकलायुताश्च मूर्तयः क्रमशः। तो शशिकला कोटीरघटित कोटीरः, यद् कोटीरः शिवेन कोटीरः भवति उत्तमाङ्गे यत् ये आभरणं मकुट इत्यादिकं, तो तत्र मकुटः शिवेन नैव धार्यते, अत एव जटा एव कोटीरः। कथं जटा एव कोटीरः, तस्मिन् कोटीरे खचितं घटितविलसत् शशिकला युताश्च मूर्तयः। सर्वेपि सर्वेषाम् उत्तमाङ्गे जटासु चन्द्रमसः कलाः खचिता भवति। उमा चण्डेश्वरी शरो नन्दी महाकालो गणेश्वरः। तो अस्य परितः उमा भवति पार्वती, चण्डेश्वरः ये चण्ड यस्य गणः, नन्दी महाकालः, गणेश्वरः, वृषभः, भृङ्गी, वृषः, तत्र नन्दी और वृष इति कश्चित् विरुक्तिः मा भवतीति। अत्र नन्दी इति गणः अपरः भवति, वृषभः अपरः भवति। भृङ्गी ऋटिः स्कन्धाः सम्पूज्य उत्तरादिदिक्षु एतेषां नन्दी एतेषां गणानां पूजनं क्रियते। गणानां पूजनं क्रियते। जी। कनक विदूरज विद्रुम मरकत मुक्ता पिता सराक्तावा पद्मा कनकंठा विक्रमाद उमाद्याग्रह गुहांतिका प्रोक्ता पुनराते पदनु च कुलिशाद्यादिक्रमेण संपूज्य प्रासाद विधानमिदं निगदितमिति सकल वर्ग सिद्धिकरम् अमुना विद्या महेश पूजां दिनशो यः कुरुते समाहितात्मा खदु संज्ञागवाप्य दृष्टभोगान् परमन्ते परिपूर्णमेति धाम। एवं एतेषां पूजा दिक्क्रमेण आशेष गणानां पूजनं विधाय वृषभभृङ्गिरिटि स्कन्द उमा चण्ड ईश्वर नन्दी इत्यादीनां पूजनं विधाय तदनन्तरं भवति दिक्षु इंद्र अग्नि यवनिरिति वरुण वायु कुबेर ईशान ब्रह्म अनंत एतेषां पूजन एतासां देवतानां पूजनं क्रियते। प्रासाद विधानमिदं निगदितमिति सकल वर्ग सिद्धिकरम्। तो कुलिशाद्याधिक्रमेण संपूज्य प्रासाद इदं प्रासाद विधानं सकल वर्ग सिद्धिकरम्। सकल वर्ग सिद्धिकरं धर्मार्थ काम मोक्षाणां प्रापकत्वं भवति प्रासाद मंत्रस्य। अमुना विधिना महेश पूजां दिनशो यः कुरुते समाहितात्मा। अनया विधेया महेश्वरस्य यः प्रतिदिनं पूजनं करोति
सतु सम्यगवाप्य दृष्टभोगान् परमन्ते परिपूर्णमेति धाम। तो ऐहिकम् अपि यथा तस्य महिमस्तोत्रस्य पाठः किं भवति, सव्रजति शिवलोकं रुद्रतुल्यस्तथात्र प्रचुरकरधनायुः कीर्तिमान् पुत्रवान्। पुत्रमान् कीर्तिमांश्च। तो एवं अस्य प्रासादमन्त्रस्य आराधकः अपि सकलवर्गसिद्धिकरः। अमुना विधिना महेश पूजां प्रतिदिनं या समाहितात्मा सन् अमुना विधिना महेश पूजां करोति स तु समवाप्य दृष्टभोगानपि प्राप्नोति और आनुश्राविकभोगानपि प्राप्नोति। तत्र परमन्ते परिपूर्णमिति धाम। आनुदृष्टानपि प्राप्नोति, आनुश्राविकानपि प्राप्नोति और सर्वान्ते शिव सायुज्यम अर्थात शिवैक्यम शिवैकतां प्राप्नोति परिपूर्णमेति धाम। वक्ष्यामि शैवागमसारमष्ट त्रिंशत्कलान्यास विधिं यथावत् सप्रपञ्च सपञ्चविर्ब्रह्मभिरीश पूर्वैः सर्ष्यादिकैः साङ्गविशेषकैश्च। इदानीं शैवागमानां सारः और अष्टत्रिंशत् कलानां न्यासविधिं यथावत् वक्ष्यामः। तत् अस्यैव उपास्तौ अस्यैव उपासनाङ्गत्वेन एतेषां अष्टत्रिंशत् कलानाम् और सारः उच्यते। तत्र शैवागमसारम् अष्टत्रिंशत् कलान्यासं च यथावत् यथाविधिं वक्ष्यामः। सपञ्चभिर्ब्रह्म पञ्चब्रह्म तत् ईशान तत्पुरुष इत्यादीनां पञ्चब्रह्म मन्त्राः अपि अभिधानं भवति। ईशपूर्वैः सर्ष्यादिकैः साङ्गविशेषकस्य ऋषि छन्द देवता इत्यादि एतेषाम् अनुष्ठानादिकं कथं करणीयम्, येषां न्यासः स्वशरीरे विग्रहादौ वा कथं भवति इति इदानीं वक्ष्यामि। पठ्यताम्। ईशोऽनुष्टुप् संज्ञगायत्यापः पुनरग्निष्टुब्बापो वामकृतिभगा हरत्तनुष्टुब्भगयुग इन्द्रियतारसरसमेतं सर्वज्ञायेति हृच्छिरस्तुमृते तेजो मालिनी पूर्वं चिक्काय ब्रह्मशिरसरिति कथितं ज्वलितशिखिकान्ते त्वनाभिबोधाय चान्वितेह शिखा वज्रणे वज्रधुराय क्वान्ते तन्त्रायेति वर्मनेत्रं च। सर्वादौ त्रितारी पंचतारी इति त्रितारी भवति ऐं ह्रीं श्रीं। त्रितारी पंचतारी भवति ऐं ह्रीं श्रीं हसघा फ्रैं हसौः। हसघा फ्रैं इति भवति खेचरी बीजम्। त्रितारी मुक्त्वा तदनन्तरं खेचरी बीजम् उक्त्वा तदनन्तरं प्रासादबीजम् उक्त्वा सर्वज्ञाय इत्यादिभिः हृदयन्यास। सर्वज्ञाय ब्रह्मणे अंगुष्ठाभ्यां नमः और नित्यचित्राय विष्णवे तरणीभ्यां नमः। अनादिबोधिताय रुद्राय विष्णवे रुद्राय मध्यमाभ्यां नमः। और स्वतंत्र शक्ति धामनी ईश्वराय नामिकाभ्यां नमः अनामिकाभ्यां नमः। और नित्य मलुप्त दृक् शक्ति धामने अनिश्चिताभ्यां नमः। और सर्वान्ते अनंत शक्ति धामने करतलगर्भिष्ठाभ्यां नमः। एवं तद्वद् हृदयादिषु अपि ऊह्यम्। वस्तिदानम् इन्द्रियतारसमेतं सर्वज्ञाय हृदयशिरस्त्वमृते तेजोमालिनी पूर्वं तृप्ताय ब्रह्मशिरसा इति कथितम्। प्रयोगे एवं भवति। तत्र साक्षात् प्रयोगम् एव तावत् अध्येष्यावः। वामदेवकलाः रजारक्षारतिपाल्या कामा संयमिनी तृषा वृत्तिस्थिरा च रुचिरश्च ब्राह्मणी मोहिनी जरा। वामदेवस्य कलाः भवन्ति। सद्योजातस्य कला भवन्ति। वृद्धिस्थितिर्जितिलक्ष्मीर्मेधा प्रज्ञा प्रभासुधा भवन्ति सद्योजातस्य अष्टौ कलाः। तद्वत् ये प्रासाद विधानम् अविधाय तदवयवभूतानां पंचब्रह्मणां विधानम् आह। वक्ष्यामीति शशि अत्र पंचब्रह्मदेवानां यथा सम्पूर्णं स्वच्छन्दतन्त्रम् एकस्य अघोर इत्यस्यैव परगः वर्तते। तद्वद् एकः ईशान गुरुदेव पद्धति ईशान इति तन्त्रम् आदाय ईशानमुखस्यैव तावत् एका पद्धतिः वर्तते।
तद्वत् अपरेषु वामदेवादीनां तत् वामकेश्वरतन्त्रं वामदेव इत्यस्य एव वर्तते। स्वतन्त्रोपासो अत्र प्रासाद अङ्गत्वेन पञ्चानामेव तावत् उपासना भवति और पृथक् पृथक् अपि अस्य उपासना शक्यते। प्रासादविधानमभिधाय तदवयवभूतानां पञ्चब्रह्मणां विधानं अंगदेष्टदा मरीच्यंशुमालिन्यः ईशानस्य कला शशिनी अंगदा इष्टा इष्टदा मरीचि अंशुमालिनी ये पंचकलाः भवन्ति ईशानस्य। निवृत्त्याद्याः चतस्रस्तत्पुरुषकला निवृत्ति प्रतिष्ठा कला निवृत्ति प्रतिष्ठा विद्या शांति शांत्यातीत भवन्ति तत्पुरुषस्य पंचकलाः। तमो मोह क्षया निद्रा व्याधिर व्याधिर मृत्युक्षदा तृषा अघोरस्य कला भवन्ति। तमो मोह क्षय निद्रा व्याधि मृत्युक्षुधा तृषा अष्टौ कला अघोरस्य भवन्ति। तद्वत् रजा रक्षारतिपाल्या कामा संयमिनी तृषा वृद्धिस्थिरा च रात्रिश्च ब्राह्मणी मोहिनी जरा वामदेव कला। 1 2 3 4 5 6 7 8 9 10 1 12 कला वामदेवस्य सन्ति। वृत्तिसिद्धिर्द्वितीयलक्ष्मी मेधा प्रज्ञा प्रभा सुधा इति अष्टौ कला सद्योजातस्य। एताश्च पञ्चब्रह्मकलाभिः सार्धं यस्तव्याः अतस्तैः सार्धं वक्ष्यामि याः स पंचभिः इति। तो अत्र इंद्रियतार समेतम इंद्रियतार पंच इंद्रिय इत्यनेन पंच एव ग्रहणं भवति। अद्य नागता किं नामधेय दिवाकर महोदयः न सम्प्राप्तः। नीरज जी अद्य दिवाकर जी न सन्ति। सन्ति वा? अच्छा ये पंच इति संख्या इंद्रियाणां पर्यायः। इंद्रियतारणां पंचतार्याम् आदौ त्रितारी भवति, तदनन्तरं खेचरीबीजं भवति, तदनन्तरं प्रासादबीजं। तो एवं आदौ पंचतारीम् उच्चार्य सर्वज्ञाय सर्वात्मने हृदयाय नमः इत्यादि हृदय मंत्र। तद्वत् पंचप्रणवयोगः शिर आदिषु अपि समानः। ये पंचत्रितारी एव पंचप्रणव इति केषाञ्चित् मते विद्यते। तृप्ताय इत्यतः पूर्वं नित्यपदं योजनीयं। नित्यतृप्ताय विष्णवे नमः। अस्रेष्वपि श्लीम् इति अस्य अनन्तरं क्लीं ज्ञेयम्। अच्छा जी। तेजोमालिनी पूर्वं तृप्ताय ब्रह्मशिरसा इति कथितं। ज्वलितशिखिशिखान्ते तु अनादिबोधाय जान्विते हर्षिका वज्रिणे वज्रधायाय स्वान्ते तंत्राय इति वर्मनेत्र। और सौः चौ वौ बिंदु युक्तम अर्थात सौम चौम हौम अलुप्त शक्ति नित्यमलुप्त शक्ति धामने शेषी स्वाहा श्रीं पशु हुम फट अनंत शक्ति अस्त्राय फट समुनिच्छदिंदो दैवतम तदंग षडगम इति कथितम करदेह मुखन्यासम मंत्री पूर्ववदाचरे। करन्यासम उपरियुक्तम देहन्यासम और देहन्यासम मूर्धनि मुख हृदय गुह्ये पादयोः और तत्र दिक्षु विदिक्षु च पूर्ववद आचरेत्। कलाः प्रमिन्यसरे देहे वक्षमाण क्रमेण। ये आसां कलानाम् ईशानादीनां कलानां शरीरे न्यासः कथं करणीयम् अग्रे वक्ष्यति। तासु पञ्चचतस्रौ अष्टौ त्रयोदश चतुर्दश द्वयम् अष्टात्रिंशत् कला सम्यगनस्तव्या मंत्रवित्तमयी। तो रक्षा रजा रक्षा रति पाल्या कामा संयमिनी क्रिया इत्यादि ईशान तत्पुरुष ईशान वामदेव सद्योजात घोर इत्यादीनां कलाः आहत्य भवन्ति 38 कला। तो आसामपि यथोक्त शरीरे यथोक्त स्थानेषु न्यासः करणीयः।
प्रणवशक्तिप्रासादयोग पदविभागश्च कथितः तत्र भविष्यत् एवं मन्त्रः भविष्यति ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां पठ्यतां भवि ब्रह्मा शिवो मे यस्य सदा शिवो रुद्राक्षो तो एकः मन्त्रः अस्य ईशानस्य भगवतः कति शक्तयः सन्ति पञ्च तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् अघोरेभ्यो घोरघोरतरेभ्यश्च सर्वतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तस्य अघोरस्य दिक्षु प्राग् यास्याम् अच अघोरस्य वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः वामदेवाय अथर्वण मंत्रम वर्तते तैत्तिरीय आरण्यके वामदेव मंत्रे और अस्मिन् तंत्रे कश्चित् भेदः वर्तते अत्र वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः कालाय नमः कलविकलनाय नमः कलविकरण इति स्थाने कलविकलन इति लिखितम् तो ये मंत्राः अथर्वणाः सन्ति कलविकलनाय नमः बलाय नमः बलविकलनाय नमः बलप्रमदनाय नमः सर्वभूत धवनाय नमो मनोन्मनाय नमः वामदेव सत्योजातं प्रपद्यामि सत्योजाताय वै नमः तत्र नमो नमः इति नास्ति पठ्यतां सद्योजातं प्रपद्य जातं प्रपद्यामि सद्यो जाताय वै ये भवति तैत्तिरीय आरण्यकस्य मन्त्रः तस्मिन् सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः इति पदमायाति किन्तु अत्र न्यासस्थाने प्रपञ्चसारतन्त्रे अथर्वणमन्त्रः वर्तते अथर्ववेदे सद्योजातं प्रपद्यामि सद्योजाताय वै नमः इत्येव पाठः वर्तते भवे भवे तो तत्र भवे अत्र खण्डकारः वर्तते भवे अभवे एवं विच्छेदः कृतम् भवे भवेनाति भवे अनादि भवे भवेनादि भवे तकार इति स्थाने दकार भवे भवेनादि भवे भजस्व मां भवो भवाय नमः भजस्व मां भवस्व मां सद्योजातं पठ्यताम् अच्छा नमो नमः भवे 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 अनादि भवे भजस्व मां भवो भवाय नमः तो एवं मंत्रे पाठभेदः वर्तते अत्र एकः विकल्पः अस्मिन् तन्त्रे यदि प्रासादमन्त्रस्य अङ्गत्वेन पञ्चब्रह्ममन्त्राणाम् आम्रेडनम् अपेक्षते न्यासादिकं वा क्रियते तर्हि ध्वनया एव रीत्या विधेयः यदि शिवार्चनादौ तत्र पञ्चब्रह्ममन्त्राणाम् अनुष्ठानं पारायणं क्रियते तर्हि तैत्तिरीय आरण्यकरीत्या एव अनुष्ठानादिकं करणीयम् न्यासक्रमः दिक्षु इति शिरो दिक्षु ऐन्द्र इत्यादिना वक्त्राणि तत्पुरुष न्यासस्थानानि उच्यन्ते ऐन्द्र इंद्र अर्थात ऐन्द्रकोणं को भवति पूर्वकोणे पूर्वस्यां दिशि तत्पुरुषः तद्वद हृदय इत्यादिना अघोरकला और गुह्ये इत्यादि वामकला पादयो इत्यादि सद्योजातकला न्यासस्थानानि अंगुलेषु अपि ओम ह्रीं ह्रौं नमः शिवाय ईशानः सर्वविद्यानां शशिने नमः इत्यादयो मन्त्राः शशिने नमः ईशानस्य कलानाम् अत्र अविधानं अष्टकलाः सन्ति परब्रह्म पञ्चब्रह्मविधानम् अविधाय तदात्मकस्य पंचात्मकस्य विधिं बदल विनियोगमाह पंचाक्षर जगदाम इति पंचाक्षर मंत्रे सर्वेषाम् अधिकार उक्तः तो रुद्र्यां पंचाध्यायी वर्तते तदा अष्टाध्याय्यां प्रथमे अध्याये किं वर्तते गणानान्त्वा जी गणानान्त्वा और शिवसंकल्प सूक्तम सूची विशम्यन्तु त्वा शिवसंकल्प द्वितीय अध्याये पुरुष सूक्तम जी तृतीय अध्याये इंद्र हाँ इंद्रसूक्तम इंद्र सूक्तम किम अप्रतिरथ सूक्तम अप्रतिरक आशुषिषानो ऋगवो न भीमो घना घना तृतीय अध्याय चतुर्थे नहीं अस्य शिवसंकल्प
अनन्तरं किं भवति एतान् आहत्य रुद्रपरकाः पञ्च एव अध्यायाः सन्ति पञ्चाध्यायी पञ्चाध्यायी अस्य दक्षिणेषु कृष्णयजुर्वेदे रुद्रपञ्चकम् इति नाम भवति रुद्रपञ्चकम् अष्टाध्याय अस्य पञ्चाध्यायान् पञ्चाध्यायाः पञ्च ब्रह्ममन्त्राः ईशानवामदेव सद्योजात तत्पुरुषघोर अघोरतत्त्व सद्योजात पञ्चब्रह्ममन्त्राः पञ्चाक्षराणि नकारः मकारः शिकारः वाकारः यकारः तो स्थूलप्रणवः भवति पञ्चाक्षरमन्त्रः तदनन्तरम् अकार उकार मकार अर्धेन्दुनाद इति भवति सूक्ष्मप्रणवः इतोपि सूक्ष्मप्रणवः भवति ये षोडश्याः पञ्चप्रणवयासाः पञ्चप्रणवात् प्रणवान्विता महाषोडशी भवति सूक्ष्मतमा तो एवं स्थूलप्रणवः रुद्रपञ्चकं ब्रह्मपञ्चकं पञ्चब्रह्ममन्त्राः पञ्चाक्षराः पञ्चाक्षराणि तदनन्तरं पञ्च अवयव ओङ्कारः इव उत्तरोत्तरक्रमेण तत्र पञ्चाक्षरे सर्वेषाम् अधिकार उक्तः न केवलं प्राप्तिमात्रेण इष्टसिद्धिः किन्तु साधितेन एव इत्यर्थः पञ्चाक्षरे सर्वेषाम् एव अधिकारः पठ्यताम् याजुष पञ्चाक्षरे केवलं ये उपनयनानन्तरं येषा स्मार्तदीक्षा जाता तेषामेव याजुष पञ्चाक्षरे अधिकारः तदैव येषां पञ्चाक्षराणां ये पाठः अपि भिन्नं भवति याजुष पञ्चाक्षरे भवति सर्वादौ प्रणवः ओङ्कारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः तदनन्तरं भवति नमन्ति ऋषयः सर्वे नमन्त्यप्सरसो गणाः स्मर्यते नरामन्ति देवेशं नकाराय नमो नमः नकाराय नमो नमः एवं महादेवं महात्मानं महाध्यानं तो एवं भवति षडक्षरे दीक्षितानाम् अधिकारः उपनीतानां शैवदीक्षायुतानां षडक्षरे अधिकारः याजुष षडक्षर पञ्चाक्षरे सर्वेषाम् अधिकारः तत्र भवति नकार किं भवति नकारस्य ये अत्र स्तोत्रम् अपि भिन्नं भवति ये नकार इत्यादीनां यक्षस्वरूपाय जटाधराय अस्य नकारस्य स्तोत्रं किं वर्तते नागेन्द्रहाराय त्रिलोचनाय लक्ष्मान्द्राय मनोहराय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय अस्मिन् नमः शिवाय अस्मिन् पञ्चाक्षरे सर्वेषाम् अधिकारः भिन्नस्य मंत्र हसो नमः अच्छाचार जाता तो कथयामि अस्य मंत्रस्य महात्म्यं किं पञ्चाक्षर मंत्रस्य यस्मिन् पञ्चाक्षरविहितविहितिं वक्षे जपतामभीष्टसिद्धिकरं सिद्धेन येन देहि प्रेत्ये हैच्च वाञ्छितं पदं लभते पञ्चाक्षरे सर्वेषाम् अधिकारः तत्र अधिकारः कीदृशं यस्य एवं पञ्चविरब्रह्म विविरत शिवमाराधयि दृग्भिराभिः मध्यप्राज्ञाम सौम्य दिग्भिः दिक्षु विदिक्षु तत्र पञ्चाक्षरीः ब्रह्माणं शिवम् आराधयेत परब्रह्मरूपं शिवम् आराधयेत् अन्यो माद्ये दिशात्पैः पुनरपि कुरुषात् धीरे यजे देवमुक्तं पाञ्चं ब्राह्मं विधानं सकलमुखयशो सकलसुखयशो भुक्तिमुक्तिप्रदञ्च पञ्चाक्षरविहितविधिं वक्ष्ये जपतामभीष्टसिद्धिकरं सिद्धेन येन देहि प्रीत्य इह च वाञ्छितं फलं लभते तो तत्र न्यासक्रमः पञ्चाक्षरस्य किम् ऐन्द्र इत्यादिना वक्त्राणि तत्पुरुषेशान न्यासस्थानानि उच्यन्ते
हरदि इत्यादिना अघोरकलान्यासः, गुह्य इत्यादिना वामकलान्यासः और पदो इत्यादिना सद्योजातकलान्यासस्थानानि। अत्र कथं स्यात् ओम ह्रीं ह्रौं नमः शिवाय ईशानः सर्वविद्यानां शशिन्यै नमः इत्यादयः मन्त्रा भवन्ति। पञ्चब्रह्मविधानमविधाय तदात्मकस्य पञ्चात्मकस्य विधिं वदन् विनियोगमाह पञ्चाक्षरीति। जगतां पञ्चाक्षरमन्त्रे सर्वेषाम् अधिकार उक्तः। न केवलं प्राप्तिमात्रेण इष्टसिद्धिः किन्तु साधितेनैव इत्याह। पञ्चाक्षरस्य येन पञ्चाक्षरं गुरुणा सकाशात् अधिगतं तेनैव सिद्धिर्पञ्चाक्षरस्य न भवति किन्तु इष्टसिद्धिः साधितेन अपि भवति। तत्र क्वचित् लिखितं ये यः दीक्षां विहीनः अपि सन् पञ्चाक्षरं जप्तुं शक्नोति इत्यस्य आशयः प्रतीयते। दीर्घो विशो विसर्गी पठ्यताम्। दीर्घो विशो विसर्गी मृत्यु साक्षी च सवाक्षरा पवनः ताराद् भवति यदस्मात् कदादिरभिधीयते मनुप्रवरः अस्याक्षराण्यतूनि च पञ्चस्यो पञ्चभूतगानि तथा जगदपि भूतारब्धं तेन हि जगदात्मातो दितास्ति मनोः। अच्छा जी, तो अंगुल्यादिन्यासः प्रोक्तं तत्पुरुषभूर् तद्योजात वामदेशे। और तदनन्तरं वक्र ऋतपादगुह्य मूर्धसु और प्राग्याम पूर्व दक्षिण पश्चिम उत्तर और उपरि मूर्धनि एवं भवति तत्पुरुषादि वक्त्राणां न्यासः। तो अस्य ध्यानं बिभ्रत्तोर्विकुठारं मृगभयवरौ सुप्रसन्नो महेशः सर्वालङ्कारदीप्तः सरसिजनिलयो व्याघ्रचरमा कवासाः ध्येयो मुक्तः परागा अमृतरसकलिता द्विप्रभः पञ्चवक्त्र यक्षकोटिरकोटिगणित तुहिनरो तुहिन रोचिष्कलोत्तुङ्गमौलिः। स्पष्टं वर्तते। एवं भगवन्तं चन्द्रमौलीश्वरं ध्यायन् पञ्चाक्षरस्य तत्पुरुषादिभिः ईशानादिमन्त्रेभ्यः न्यासं कृत्वा अक्षरलक्षचतुष्कम् अर्थात् 20,00,000 अस्य जपं कुर्यात्। जप्यात् तावद् सहस्रमपि जुह्यात् अर्थात् 4,000 परिमितम् अस्य होमं कुर्यात्। शुद्धतिलैर्घृतैर्वा दुग्धान्नैर्दुग्धभूरुहैर्मत्वा तत्पुरुषादिस्वरूपाणि। तो एवं जपो होम तर्पण मार्जन विप्रभोजनादिकं कुर्यात्। तत्पुरुषादीनां स्वरूपाणि पठ्यताम्। जी भाई। तत्पुरुषाद्या सर्वे प्रधान प्रोक्ता बाहुहेति तः उल्लखित मुख चतुष्का तेजो रूपो विलक्षण त्रिषा आवृत्तिलाद्य मूर्तिभिरंगैरन्या प्राप्यंगन पादै अपरो मादिभिरपेन्द्राब्दैरपरा तथा युधि प्रोक्ता कथयामि मनो विधान मन्यन् मुनिपूजयं प्रवरं पिनाकपाणे तवनौ परिकल्प्य पीठमङ्गन् अङ्गान्यपि विन्यस्य तथैव मंत्रवर्णान् हिन्मुखांसोर्युग्मेषु षड्वर्णान् प्रमथोन्यथेत् कंठमूले तथा नाभौ पार्श्वे पृष्ठहृत्सु च। तो युक् पार्श्वयुक् हृदये स्कन्धयोः उरुयुग्मेषु षड्वर्णान् न्यसेत्। अत्र षड्वर्णानि सन्ति एतत्पुरुष इत्यादीनां। यद्वा पञ्चवर्णान् प्रणवम् आहत्य षड्वर्णानि भवन्ति। स्वतनौ परिकल्प्य पीठमङ्गान्यपि विन्यस्य तथैव मन्त्रवर्णान्। प्रणवस्य भूतयोन्यात्मकत्वम् इतरेषां भूतात्मकत्वं च वदन् प्रणवस्य भूतयोन्यात्मकं प्रणवेन ओंकारेणैव सर्वं प्रणवस्य भवति अकार उकार मकार इत्यादीनां प्रभवाप्ययौ हि भूतानां। प्रभवः अप्ययः यस्मिन् भवन्ति भूतानाम् अत एव भूतयोनि एष योनिः एष सर्वज्ञः एषोऽन्तर्याम् एष योनिः सर्वस्य प्रभाप्ययो हि भूतानाम् एवं माण्डुक्यश्रुतिः वर्तते।
तो प्रणवस्य भूतयोन्यात्मकत्वम् इतरेषां नकारं मकार शिकार वाकार यकाराद्यक्षराणां भूतात्मकत्वम् आकाशवायोः अग्निः अप पृथिव्यात्मकत्वम् एवं च वदन्यासादौ मन्त्रविशेषान्नाह तारादिति अनेन च अक्षरतत्त्वन्यासः सूचितः प्रोक्तं पूर्वमिति प्रसाद प्रासाद इत्यर्थः अम्बीयम् आयशक्तिः आयशक्तिः मन्त्रमिदं सुधीरिति मन्त्रार्थगत प्राप्तं मानस इत्यर्थः अस्य पञ्चाक्षरमन्त्रस्य परिशिष्टे अस्मिन्नेव ग्रन्थे भाष्यं वर्तते तस्य अस्य ग्रन्थस्य समाप्तौ तत्त्वयं किञ्चित् विस्तरेण क्लेष्यामः किन्तु अत्र तत्पुरुष इत्यादीनां ध्यानं वर्तते नमोस्तु स्थाणुभूताय ज्योतिर्लिङ्गव्रतात्मने चतुर्मूर्तिवपुश्चाय भासिताङ्गाय शम्भवे अनेन मन्त्रेण निजदेहे समाहितः सन् न्यासादिकं कुर्यात् मन्त्री पुष्पाञ्जलिं सम्यक् त्रिंशः पञ्चश एव त्रिशः त्रिपुष्पाञ्जलित्रयं दत्त्वा पूर्वोक्त एव पीठे प्रागङ्गैः मूर्तिभिः शक्तिभिस्तदनु वृषपालचण्डदुर्गा गुहनन्दिगणम सैन्यपाः पूज्याः तदनन्तरं वृषपाल तत्र वृषपाल इति कश्चित् गणविशेषः भवति नो चेत् वृषपालनन्दी इति तु अस्ति एव नन्दिकेश्वरः वृषपाल इति भवति गणः तो वृषपालः चण्डः दुर्गा गुहः स्कन्दः नन्दिः गणपः गणेशः सैन्यपाः पूज्याः सैन्यपा गणपाः भगवतः शिवस्य न्यासादीनामनन्तरम् एतेषां सैन्यपानां गणपानां पूजनं कुर्यात् पूजाश्च वासवाद्या पुनरुपहारे क्रमेण भक्तिमता अभ्यर्चिते हुते च स्तोतव्यस्तवेन पुनरीशः नमो विरिञ्ज विष्णुष भेदेन परमात्मने सर्गस्थितिसंहारव्याहृति व्यक्तमूर्तये नमश्चतुर्धा प्रोद्भूतभूतभीतात्मने भुवः भूरिभारार्तिसंहरद्रे भूतनाथाय शूलिने विरिञ्जि विष्णु ईश इत्यादि भेदेन एक एव परमात्मा स्फुरति किं वर्तते बहलरजसी विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे ॐ तत्परायित्व सत्तोद्रिक्तो निराय नमो नमः न सम्पूर्णं किं वर्तते सम्पूर्णं सत्तोद्रिक्तौ प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः निस्त्रैगुण्य शिव एव तत्तत् संसर्गोपाधिभेदेन रजः सत्त्व इत्यादि अवचिन्नः सन् विरिञ्चि विष्णु ईशति भेदेन त्रिधा स्फुरति सर्गस्थितिसंहारव्याहृति व्यक्तमूर्तये नमश्चतुर्धा प्रोद्भूत भूतभिः भूतभूतात्मने नमः ये पंचभूताः चतुर्धा एषु प्रोतः भूरि भारार्ति संहर्त्रे भूतनाथाय शूलिने तदनन्तरम् अनुग्राहक इत्यादि रूपेण पंचकृत्य विवेक्षया भगवतः पंचमूर्तयः पंच मुखानि सन्ति विश्वग्रासाय विलसतकालकूटविशासिरे तत्कलङ्काङ्कित क्लीव नीलकण्ठाय ते नमः नमो ललाटनयन प्रोल्लसत्कृष्णवर्तमना त्वस्तस्मरनिरस्तादि योगित्येयाय शम्भवे त्वस्य तदनन्तरम् अर्धनारीश्वरस्य नमो देहादकान्ताय दग्धदक्षत्वाय च चतुर्णेषु चतुर्वर्गेषु विशिष्टार्थदायिने मायिने नवे अणोः स्थूलः सूक्ष्मः इत्यादि भगवतः ये व्यक्ताव्यक्तरूप इत्यादीनां स्वरूपाणां स्तुतिः श्वः विचारयिष्यामः अत्र पञ्चाक्षरस्य किं वदति अस्य किञ्चित् प्रसङ्गवशात् तत्र पञ्चाक्षरस्य निरूपणं जातं वस्तुतः तु सप्तविंशः पटलः केवलं प्रासादं पराप्रासादमन्त्रस्य मन्त्रस्य प्रतिपादकं वर्तते अग्रेष्वाध्यक्षाम ओं नमो अम्पदार्थाय लोकानां सिद्धेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने
ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासम। नारायण